अहंकारस्य च त्यागः प्रमादस्य च निग्रहः संतोषश्चैकचर्या च कूटस्थं श्रेय उच्यते। त्याग संतोषादि भावैः समन्विताः प्रमादाहंकारादीनां च निग्राहकाः प्रियाः वार्तावली वीक्षकाः वार्तावल्याः नवीने हि अंके ससम्मानम् अभिनन्दनं वन्दनं स्वागतं च करोमि। एषः अहं गवीशद्विवेदी। उपस्थितस्य एतस्य हि नारायणदत्तमिश्रस्य अपि नमनाञ्जलिं स्वीकृत्य उपकुर्वन्तु तत्र भवन्तः सुधीयः दर्शकाः। संस्कृतकार्यक्रमः एषः लोकसम्बद्धान् विविधविषयान् उपस्थाप्य जनानां ज्ञानम् अभिवर्धयति। ज्ञानार्जनक्रमे च विशेषरूपेण सहायकानि भवन्ति प्रत्यङ्कम् अस्माभिः प्रदर्श्यमानानि सुभाषितानि। प्रस्तुतीनाम् आद्यक्रमे तावत् अधुना समयः अस्ति एतदङ्कीय सुभाषितस्य। आयुषः क्षण एकोऽपि न लभ्यः स्वर्णकोटिभिः सचेतो विफलो याति कानो हानिस्ततोऽधिका। जीवन का एक क्षण करोड़ों स्वर्ण मुद्राओं को खर्च करने से भी नहीं मिलता। अगर वही क्षण व्यर्थ बीत गया तो सचमुच उससे अधिक हानि क्या होगी? A moment of life is not obtained even by spending crores of gold coins. If that moment had elapsed in vain, then what would indeed be more harmful than that? शोभनम् सुभाषित रूपः अमूल्यनिधिः एषः सततम् अधिविश्वं प्रसृतः भवेत्। तद्गतशिक्षाः च अस्माकं जीवने परिष्कृतिं समानयेयुः। परिष्कृतये वस्तुतः विविधज्ञानान्विताः जागतिकानुभवाः च भवन्ति अपेक्षिताः। देशे विश्वे च कुत्र किं जायमानमस्ति इति नूनं सर्वैः ज्ञातव्यमेव। सत्यं। तस्मादेव विगतसप्ताहावधौ घटिताः देश-विदेशगताः घटनाः वार्तारूपेण संकलय्य अस्माभिः अत्र प्रस्तूयन्ते प्रवाहमयस्वरेण। प्रधानमंत्री नरेंद्र मोदी कृषकेभ्यः प्रमुखयोजनाद्वयं समारब्धवान्। तावत् प्रधानमंत्री धनधान्य योजनया अथ द्विदलानाम् आत्मनिर्भरताभियानेन उत्पादने भवेत् अभिवृद्धिः। तत्र च प्रधानमंत्री कृषकैः सह संवादं तेषां च सम्माननमपि कृतवान्। प्रधानमंत्री नरेंद्र मोदी जियो वर्ल्ड सेंटर इत्येतस्मिन् सम्मेलनकेन्द्रे ऐषमः ग्लोबल फिनटेक फेस्ट इत्याख्ये कार्यक्रमे ब्रिटेन देशीयं स्वसमकक्षं प्रधानमन्त्रिणं कीर स्टार्मर इत्येतं मिलितवान्। तावच्च उभयोः मध्ये आर्थिक-वाणिज्यिक-सहयोगादिषु क्षेत्रेषु उल्लिखिता द्विपक्षीय व्यापक रणनीतिक सहभागिता समीक्षिता। प्रधानमंत्री नरेंद्र मोदी प्रायः 9.5 कोटि मूल्यस्य नवी मुम्बई अन्ताराष्ट्रिय विमानपत्तनस्य प्रथमचरणम् उद्घाटितवान्। विमानपत्तनं हि एतत् भारतस्य बृहत्तमा ग्रीनफील्ड इत्याख्या विमानपत्तन परियोजना अस्ति, या हि सार्वजनिक वैयक्तिक सहभागितायाः अन्तर्गतं विकसिता अस्ति। केन्द्रीय वाणिज्योद्योग मंत्री पीयूष गोयलः कतर देशस्य राजधान्यां दोहा इत्यत्र एकीकृत राशिप्रदानमाध्यमस्य UPI इत्येतस्य शुभारम्भं कृतवान्। अत्रावसरे असौ प्रोक्तवान् यदेषा राशिप्रदानगता सुविधा भारत-कतर देशयोः मध्ये आंकिकीय वित्तीय सहयोगेभ्यः कीर्तिमानं संस्थापयिष्यति। बिहार विधानसभा निर्वाचनार्थं दिनाङ्काः समुद्घोषिताः। तत्र चरणद्वये निर्वाचनं भविष्यति। प्रथमे चरणे 21,100 संख्याकेभ्यः विधानसभासनेभ्यः नवम्बर मासस्य 6 दिनाङ्के, तत्रैव द्वितीयचरणे 22,100 संख्याकेभ्यः विधानसभासनेभ्यः नवम्बर मासस्य 11 दिनाङ्के मतदानं निर्धारितमस्ति। मतगणना च नवम्बर मासस्य 14 दिनाङ्के भविष्यति। दीपावल्याः पावनावसरे पवित्रायाम् अयोध्यानगर्याम् ऐषमः भव्यः दिव्यः च दीपोत्सवः आयोजयिष्यते। दीपोत्सवे तावत् 28 लक्षसंख्याकाः दीपाः प्रज्वालिताः भविष्यन्ति इति लक्ष्यं निर्धारितमस्ति। निर्धारितदीपेषु 26 लक्षसंख्याकाः दीपाः सरयूतटे अथ राम की पैड़ी इत्यत्र प्रज्वालिताः भविष्यन्ति। अयोध्या नगर्यां श्रीराम मन्दिरे नवम्बर मासस्य 25 दिनाङ्के ध्वजारोहण कार्यक्रमस्य आयोजनं भविष्यति, यत्र प्रधानमन्त्री नरेंद्र मोदी सम्मिलितः भविष्यति। शुभावसरम् एतम् आलक्ष्य तत्र अयोध्या नगर्यां श्रीराम जन्मभूमि तीर्थक्षेत्र न्यासेन सर्वाः सज्जाः विधीयमानाः सन्ति। प्रवाहि वार्ताभिः ज्ञातः संसारगतः विविध घटनाक्रमः
सम्प्रति च केन्द्रजप्रभागे एव क्रमः वृत्तविशेषस्य प्रस्तुतेः। जानीमः एव राष्ट्रिय स्वयंसेवक संघस्य शताब्दी सम्पूर्तिवर्षानुष्ठानं विजयदशमीतः अस्ति समारब्धम्। तदनुषङ्गेण संघे विविधसङ्घटनेषु च विविधकार्यक्रमाः सन्ति आयोज्यमानाः। संघसम्बद्धानि प्रायः 40 संघटनानि समाजे कार्यरतानि सन्ति। तेषु एव विद्याभारती इत्याख्यं शैक्षिकसङ्घटनमपि अन्यतमम्। तद् आश्रित्य एव वृत्तमस्ति अद्य प्रस्तूयमानम्। सा विद्या या विमुक्तये इत्येतत् सूक्तिगाम्भीर्यं प्रकटयितुं समाजे एतत् सम्प्रसारयितुं किं वा शिक्षाक्षेत्रे च समानेतुं सततम् अपेक्षितः भवति साधनाविशेषः। एतमेव साधनाविशेषं प्रतिफलयितुं राष्ट्रिय स्वयंसेवक संघ प्रेरणया राष्ट्रे विद्याव्यवस्थाद्युत्या विद्योतते विद्याभारती इत्याख्यम् अखिल भारतीयं शिक्षणसंस्थानं हि महनीयम्। यद् निखिले अपि भारतवर्षे विद्यायाः किं वा शिक्षायाः स्तरम् उन्नेतुं गतशताब्द्याः 25तमाब्दतः अस्ति सर्वथा सन्नद्धम्। गतशताब्द्याः 25तमाब्दे तदा उत्तरप्रदेशस्य गोरखपुरनगरे सरस्वती शिशुमन्दिर योजनायाः जातः आसीत् समारम्भः। ततः शनैः एतस्य शिक्षणसंस्थानस्य शाखाः सम्पूर्णे अपि भारते प्रसृताः। वस्तुतः विद्याभारत्याः उद्देश्यं नूनं भारतीयसंस्कृतेः उत्कृष्टतायाः, गौरवमय्याः परम्परायाः, राष्ट्रीयतायाः च संरक्षणं संवर्धनमस्ति इति सर्वेभ्यः सुविदितमेव। विद्याभारती परंपरा भारत की संस्कृति के प्रति मूल्यों और आदर्शों का भाव पैदा करने वाली, राष्ट्रीयता के भाव को जागरण करने वाली देश की अग्रणी संस्था है। विद्याभारत्या स्थापितेषु व्यवस्थापितेषु च विद्यालयादिषु भारतीय शिक्षा पद्धतेः वैशिष्ट्यं दृष्टिगतं भवति। एतेषु विद्यालयेषु पाठ्यक्रमं समेत्य युगपदेव नैतिक शारीरिक शिक्षाभ्यासः कार्यते। सहैव अनायासं विशेषतः च प्रतिपदं दृष्टिगता भवति अत्र संस्कृतस्य सुस्थितिः अपि। यतः संस्कृतं न भाषा मात्रं, वस्तुतः इदं तु ज्ञान विज्ञान संस्कृतिगत विविधतत्त्वानां प्रभासकम्। संस्कृत शिक्षकरूपेण अस्माकं दायित्वम् अस्ति यत् सर्वत्र संस्कृतसम्प्रसारः स्यात्। संस्कृतसम्प्रसारे सति भारतीयसंस्कृतेः अपि नूनं सम्प्रसारः स्यात्। विद्याभारती वस्तुतः संस्कृतम् एकम् आधारभूत विषयरूपेण स्वीकरोति। तद् आधृत्य विद्यालयेषु बहवः कार्यक्रमाः भवन्ति। यथा अस्माकं NCF मध्ये अपि वर्णितम् अस्ति यत् गतिविधि आधारिता क्रियाकलापाः भवन्तु। एतत् आधृत्य प्रश्नमञ्चः, गीताप्रश्नोत्तरी, शब्दकोश अवलोकन इत्यादयः विविधाः प्रतियोगिताः भवन्ति। विद्याभारत्या विशिष्टैः प्रश्नमञ्चाद्युपक्रमैः संस्कृतस्य संरक्षणेन संवर्धनेन सह अपि संस्कृतिबोधविषये भगीरथप्रयत्नः क्रियते। भारतीयां संस्कृतिं तद्गतेतिहासाधृतां जागरूकतां, भारतभूमेः महिमानं, राष्ट्रीयमहापुरुषाणां च गरिमाणं तु सविशेषम् अवबोधयति छात्रान् विद्याभारती इत्याख्यं विशिष्टं शिक्षणसंस्थानम्। येन पाठ्यक्रमगतमेव ज्ञानं छात्रेषु न सम्प्रसृतं भवति, प्रत्युत ते छात्राः स्वगौरववर्धकरिक्थानां विषये अपि रुचिपूर्वकं ज्ञात्वा भारतेन भारतात्मतत्त्वेन सह संपृक्ताः भवन्ति। बच्चे को भारतीय संस्कृति उसकी जानकारी रहे और अपने समाज के मध्य, अपने परिवारों में भारतीय संस्कृति, क्योंकि हम सब जानते हैं भारत विश्व गुरु अपनी संस्कृति के कारण से कहलाता है। विद्याभारती अखिल भारतीय शिक्षा संस्थान सभी जगह जो है अपना संस्कृति और संस्कृत
का एक सामूहिक कार्यक्रम संस्कृत महोत्सव के नाम से करता है और ये प्रतियोगिता हमारे विद्यालय स्तर से स्टार्ट होकर विभाग पर आती है, विभाग के बाद प्रांतीय स्तर पर आती है। निश्चयेन यदा पाश्चात्य संस्कृतेः प्रभावः शैक्षिके जगति अधिक प्रवृद्धः दरीदृश्यते तदा विद्याभारती नाम्नी विशिष्टा हि संस्था भारतीयतायाः शाश्वतं स्वरं यथा संभवं सर्वत्र प्रसारयन्ती आलक्ष्यते। नारायणदत्तमिश्र विहितं वार्तावलीवृत्तं डीडी न्यूज़। सा विद्या या विमुक्तये नियुक्तये च इत्थं हि कालोपयोगि पथ्यम् आश्रयणीयम् अस्माभिः। दर्शकाः, विद्यायाः उपार्जनार्थं भवति आवश्यकता शास्त्रप्रबोधकानाम् आचार्याणाम्। अत एव वार्तावल्यां तृतीयप्रभागे वयं यथावसरं देशस्य विविधानां संस्कृताचार्याणां संवादान् अत्र प्रदर्शयामः। तावत् एतस्मिन् संवादक्रमे एतदङ्कीयः संवादातिथिः अस्ति विशिष्टः, यः भारतस्य पूर्वोत्तरराज्ये संस्कृतशिक्षां प्रदाय छात्रान् संस्कृतान् करोति। अस्माकं सहयोगिन्या डॉक्टर लता वशिष्ठेन साधिते एतस्मिन् संवादे कः अस्ति अतिथिः, के च सन्ति तदीयविचाराः इति जानीमः। नमस्कारः दर्शकाः, वार्तावल्याः एतस्मिन् विशिष्टे संवादक्रमे संस्कृतस्य कृते निजजीवनं समर्पिताय राष्ट्रपतिना सम्मानिताय प्रसिद्धाय संस्कृतलेखकाय चिन्तकाय संस्कृतकवये डॉक्टर बुद्धेश्वर षडङ्गीवर्याय सादरं नमः। वार्तावल्याम् अभिनन्दनानि महोदय। स्वागतं सुस्वागतं। महोदय, संस्कृतेन सम्बद्धेषु विभिन्नेषु क्षेत्रेषु अनेकवर्षेभ्यः भवान् सततं कार्यलग्नः अस्ति। अत्र एतत् ज्ञातुम् इच्छामि यत् कदा कथं च भवदीयं संस्कृतमयं जीवनं समारब्धम्। मम जन्मनः एव मम पिता उक्तवान् यत् अयमेव संस्कृतविद्वान् भविष्यति। एतदर्थम् अस्माकं उत्कलस्य प्रसिद्धे आर्यसमाजस्य गुरुकुल आश्रमे मम प्रवेशः तेन कारितः। ततः प्रभृति नाम सप्तमकक्षातः प्रारभ्य गुरुकुलपरम्परायाम् एव अहं संस्कृतशिक्षां प्राप्तवान्। ततः आगत्य बालेश्वरमण्डले बागेश्वरी संस्कृतमहाविद्यालये, भोगराई मध्ये श्यामसुन्दर संस्कृतमहाविद्यालये, ततः जगन्नाथस्य कृपया पुर्यामेव संस्कृतसेवा निमित्तमेव अहं समयं प्राप्तवान्। तत्र प्रसिद्धः विद्वांसः, प्रसिद्धः भागवत प्रसाद त्रिपाठी महोदय, हरे कृष्ण शतपथी महोदय प्रमुखाः आसन्। तेषां चरणकमले उषित्वा संस्कृत साहित्यस्य, वैदिक साहित्यस्य, उत्कल साहित्यस्य च अध्ययनं मया अकारि। अस्तु महोदय, साम्प्रतं तु भवान् मणिपुरे तत्र संस्कृतस्य प्रचारप्रसारं करोति, संस्कृतम् अध्यापयति अपि। तर्हि भवान् तत्र सप्तभगिनीषु स्थापिते मणिपुरे यत्र हि प्राकृतिकवातावरणं, सौन्दर्यमयं वातावरणम् अस्ति, तत्र संस्कृतस्य कीदृशीं स्थितिं पश्यति भवान्? वस्तुतः सप्तभगिनी नाम्ना नामितः मणिपुर अत्यन्तं प्रकृतिदृष्ट्या सुन्दरं वर्तते। तत्र यः कोऽपि गच्छति संस्कृतस्य वातावरणम् अनुभवति। मया मणिपुरे अनुभूतः जब अस्माकं भारतीय ज्ञान परंपरा जावत् या प्राचीन परंपरा वर्तते, वैदिक परंपरा इदानीं जावत् तत्रैव सम्यक्तया एव परिपालिता अस्ति। जनाः भारतीय वस्त्रं परिधानं कृत्वा विवाहादि कार्यक्रमे गच्छन्ति, श्राद्धादिकं कार्यक्रमे गच्छन्ति, ग्रामदेवत्याः पूजा भवति, प्रकृति पूजनं भवति। अतः मया तु तत्र हृष्टचेतः एव कार्यं कर्तुं प्रारब्धम्। अहं तत्र संस्कृतस्य प्रचाराय स्वतन्त्रतया एव संकल्पः गृहीतः। ते इदानीमपि हिंदीं संस्कृतं च न प्रीणन्ति, तथापि मया प्रयासः कृतः। वैष्णवधर्मस्य प्रचाराय नेशनल सेमिनार जातीय आलोचना चक्रं कृतं, ग्रामं ग्रामं गत्वा संस्कृते प्रचारं कृतं। तत्र तु दरिद्राणां कृते स्वतन्त्रतया एव स्थापितः अस्ति कैम्प। तत्र गत्वा रिलीफ कैम्प मध्ये गत्वा औषधं खाद्यं च प्रदाय तेषां रुचिः संस्कृतं प्रति एकस्य संस्कृतजनस्य यत् कर्तव्यं वर्तते तत् कर्तव्यं मया तत्र अकारि। एतदर्थं ते इदानीं प्रीताः सन्तः स्वयमेव आगच्छन्ति। अहो मनोहर एव परिवेशः भवति संस्कृतस्य।
एतेन सम्बद्धः एव मम अग्रिमः प्रश्नः अस्ति महोदय, यत् तत्र छात्रेषु वस्तुतः सामान्यजनेषु संस्कृतस्य अध्ययनाध्यापनं भवान् कीदृग्गतिविधीनां प्रयोगं करोति, अथ ये संस्कृतज्ञाः सन्ति, संस्कृतं पठन्ति, तेषां जीवने संस्कृतं पठित्वा कथं परिवर्तनं पश्यति भवान्, विशेषतः छात्रेषु? अहं तु तत्र आदौ तु तेषां सामाजिकरीतिं पुनश्च रुचिं मया अनुभूतः, परीक्षितः। ते जनाः प्रकृतिप्रियाः, अतः तत्र गत्वा प्रथमतः एव ओपन एयर क्लासरूम मया एव निर्मितः। तेन किं न ओपन एयर क्लासरूम वृक्षस्य अधोभागे उषित्वा छात्राः पठन्ति। वृक्षस्य अधोभागे मया तु ब्लैकबोर्ड इव कृत्वा तत्रैव महाभाष्यस्य सूत्राणि, व्याकरणसूत्राणि, ज्योतिषस्य सूत्राणि, गीतावाक्यानि एव संस्थापितानि। तदनन्तरं ते तत्रैव उषित्वा वार्तालापं कुर्वन्ति, तदपि पश्यन्ति। ततः गत्वा संस्कृतस्य उच्चारणम् एव अहं तावत् कारितवान्। तेन किं ते झटित्येव आगत्य आचार्याः किं वदन्ति, आचार्याः अस्माकं तु उपकारकाः, संस्कृतेन एव मया तु उक्तं यत् संस्कृतं यदि भवन्तः पठिष्यन्ति सम्पूर्ण भारतवर्षे कुत्रापि वृद्धिर्भविष्यति। सत्यं। केवलं मणिपुरी पठिष्यन्ति चेत् मणिपुरे एव भविष्यति। एतदर्थम् अस्माकम् आर्थिकसमस्यायाः दूरीकरणार्थं, सामाजिकचेतनायाः वर्धनार्थं च संस्कृतं प्रति भवतां रुचिः अपेक्ष्यते। तदनन्तरमेव इदानीं संस्कृतस्य किमपि वातावरणं तत्र जातं, ते संस्कृतं पठितुम् आगच्छन्ति। अस्तु महोदय, एतत् तु बहु सम्प्रेरणात्मकः विचारः यत् भवता तत्र छात्रान् उक्तवान्, भवता तत्र छात्राः उक्ताः यत् संस्कृतम् अधीत्य ते सम्पूर्णे अपि देशे कार्यं कर्तुं शक्नुवन्ति। अस्तु महोदय, बहु शोभनम्। अग्रे सरामः। भवान् प्रसिद्धः संस्कृतलेखकः, भवता अनेकानि पुस्तकानि लिखितानि, तत्र मर्त्यवैकुण्ठमहाकाव्यं पुस्तकमपि भवता रचितं। मर्त्यवैकुण्ठमहाकाव्यस्य महत्त्वविषये कृपया दर्शकान् ज्ञापयतु, अथ वर्तमानसमये एतद् महाकाव्यं कथं लाभप्रदं भवितुमर्हति इत्यपि वदतु। मर्त्यवैकुण्ठमहाकाव्यस्य रचना मया तावत् साक्षात् भगवतः आशीर्वादेन एव कृता। पुस्तकस्य प्रमुखः विषयः भवति तिरुपतिस्थ भगवान् नारायणः वा सप्ताद्रिनाथ वेङ्कटाचलनाथ। अतएव वेङ्कटेशं मुररीकृत्य तत्र 43 सर्गाः सन्ति, प्रायशः सहस्राधिकाः श्लोकाः तत्र रचिताः। तत्र प्राचीनतत्त्वमुररीकृत्य अर्वाचीनकाले तस्य कः सम्बन्धः, अर्थात् नारीशिक्षायाः आवश्यकता, तत्रैव प्रसङ्गक्रमे सप्तम अष्टम नवमेषु नारीशिक्षाविषये, प्रकृतिसुरक्षायाः चिन्तनं, तदपि पर्यावरणचिन्तनं, भक्ति माध्यमेन राष्ट्रस्य रक्षा, राष्ट्र समृद्धि कथं स्यात्, तदर्थमेव तत्र मया तु बहवः श्लोकाः एव संस्थापिताः। अस्तु महोदय, अग्रे सरामः। तर्हि भवान् संस्कृतकविः अपि अस्ति। अत्र एकं निवेदनं यत् संस्कृतमाध्यमेन संस्कृतानां पद्यानां प्रयोगपुरस्सरं कथं संस्कृतं पाठयितुं शक्नुवन्ति जनाः, संस्कृतप्रेमिणः, संस्कृतशिक्षकाः वा, यदि भवान् अत्र संविभाजयति चेत् संस्कृतशिक्षकाः प्रेरिताः भविष्यन्ति? पश्यन्तु, संस्कृते भागद्वयमस्ति। केचित् तु शास्त्रम् अधीत्य शास्त्राणां भाषामेव प्रयोजयन्ति, केचित् तु नवीनाः शास्त्रस्य तत्त्वमुररीकृत्य सरलभाषाम् एव प्रयोजयन्ति। ये सरलभाषां प्रयोजयन्ति ते वस्तुतः एव धन्याः, ते तु प्रोत्साहनीयाः। किमर्थमिति कृते संस्कृते तत्त्वं वर्तते, पुनश्च भाषा तु सरला। ते किं कुर्वन्ति, आञ्चलिकभाषामुररीकृत्य भाषायां ये संस्कृतशब्दाः अस्ति, पश्यन्तु पश्चिमबङ्गे जनाः जलं वदन्ति, जलं खादामः, जलं पिबामः, झटित्येव जलं पिबामः यदि वदति संस्कृत बङ्गस्य कश्चन जनः झटित्येव वदुं पारयति। यदि आञ्चलिकभाषामुररीकृत्य ये शब्दाः तत्र सन्ति तेषां शब्दानां संस्कृतीकरणं स्यात् एवं संस्कृतीकरणमाध्यमेन वयं पाठयामः, तर्हि इयं भाषा जनभाषा भवेत्, सर्वेषां प्राणेषु नवीनं स्पन्दमेव आनयति, नास्त्यत्र सन्देहस्य। अस्तु महोदय, भवान् संस्कृतकविः, संस्कृतकविना श्लोकपाठः, पद्यपाठश्रवणं वा तत्र चित्ताह्लादकं भवति। अत्र स्वीयां रचितां कवितां, प्रियां कवितां वा अत्र दर्शकान् श्रावयतु कृपया। मम कृते तु कवेः कृते सर्वाः कविताः प्रियाः, यथा मातुः कृते सर्वे सन्तानाः एव प्रियाः, तथापि पश्यन्तु नवान्नभक्षणं जानन्ति, उत्कलस्य पश्चिमभागे नवसस्येष्टि क्रियते भाद्रवमासे,
गणपति देवतायाः पूजनानन्तरं पञ्चमी तिथि आगच्छति, शुक्लपञ्चम्यामेव क्रियते। अस्तु, तादृशीं परम्पराम् उदरीकृत्य मया लिखितं। पश्यन्तु, संस्कृतप्रतिभा वर्तते, संस्कृतप्रतिभामपि सा कविता प्रकाशिता। इदानीं भवतां पुरस्तात् उपस्थापयामि। मतो भायान् माता कृषककुललक्ष्मीरविरता श्रियं हन्ति श्रीरिजा सुरमुनिनिरेड्या कुणपजां कृपादृष्ट्या भाद्रे जनयति हि धान्यं क्षितितले क्युदार्तिं संहर्तुं हरबसति पदमा नररमा। भगवतः श्रीकृष्णस्यैव स्तुति। नमस्तुते कृष्णकुशाग्रबुद्धे शास्त्राब्धिचारिन् जितमारगात्रिन् तव प्रसादात् सरसं भवेन् मे श्रीमर्त्यवैकुण्ठमिदं सुकाव्यम्। बहुशोभनं महोदय, बहुशोभनम्। अत्र भवता तत्र दर्शकान् अत्र भवता लिखिताः कविताः तत्र श्राविताः। भवते भूरिशः धन्यवादाः। संस्कृतिः एव भारतम् अन्येभ्यः देशेभ्यः पृथक् करोति। एतस्मै कार्याय भवान् तत्र संलग्नः अस्ति। संस्कृत तत्र भवता स्वीयविचाराः अपि अस्माकं दर्शकैः सह संविभाजिताः। मन्ये अस्माकं संस्कृतप्रियाः दर्शकाः, संस्कृतशिक्षकाः अपि भवतः विचारैः सम्प्रेरिताः भवेयुः। कार्यक्रमाय समयः प्रदत्तः। भवते भूरिशः धन्यवादः महोदय। नमस्कारः। जयतु भारतं, जयतु संस्कृतं। नमस्ते। नमो नमः। शोभनः ज्ञानवर्धकः च संवादः सिद्धः एषः। ज्ञानं विज्ञानमद्भुतं ज्ञानवर्धकसंवादात् परं सम्प्रतिक्रमः संस्कृतसङ्गीतद्वारा मनोरञ्जनपरः। एतदर्थं च वार्तावल्यां संकल्पिता अस्ति संस्कृतसङ्गीतनिर्झरी। अवलोकयामः तावत् संस्कृतसङ्गीतसमन्विताम् एतदङ्कीयां प्रस्तुतिम् एताम्। सुवर्णपद्मिनी तटान्त दिव्यहर्म्यवासिने सुपर्णवाहन प्रियाय सूर्यकोटितेजसे अपर्णया विहारिणे फणाधरेन्द्रधारिणे सदा नमः शिवाय ते सदा शिवाय शम्भवे सतुङ्गभङ्गजह्नुजा सुधांशुखण्डमौलये पंकजा सुहृत्कृपीट योनि चक्षुषे भुजंगराज मंडनाय पुण्यशाली बंधवे सदा नमः शिवाय ते सदा शिवाय शंभवे चतुर्मुखाननारविन्द वेदगीत भूतये चतुर्भुजानुजा शरीर शोभमानमूर्तये चतुर्विधार्थदान शौण्ड ताण्डव स्वरूपिणे सदा नमः शिवाय ते सदा शिवाय शम्भवे शरण्यशाकर प्रकाश मन्दहास मञ्जुलाधर प्रवाल भासमान वक्त्रमण्डल श्री करस्फुरत् कपाल मुक्त विष्णु रक्तपायिने सदा नमः शिवाय ते सदा शिवाय शम्भवे सुमधुरायाः सङ्गीतप्रस्तुतेः समनन्तरं कार्यक्रमः अवसानवेलां यावत् सम्प्राप्तः। अत्र क्रमे पुनरपि विज्ञापयामः वयं यत् भवदीयाः सन्देशाः अस्माभिः सततम् आप्यमानाः सन्ति। इतोपि परामर्शान् प्रतिस्पन्दनानि च भवन्तः अत्र लिखितेषु सङ्केतेषु प्रेषयन्तः भवन्तु। भवदीयपरामर्शानुगुणम् अग्रे आचरितुम् अवश्यं प्रयतामहे वयं। तावत् स्वशुभकामना वचोभिः वार्तावली कार्यक्रमस्य अभिषेकं सततं कुर्वन्तु। अस्मान् च अनुज्ञापयन्तु अग्रिमाङ्कसज्जतायै। भवेत् तावत् शं शुभं शिवं च। नमो नमः।